पुनः आप सभी लोगों का श्रीमद् भागवत महापुराण प्रथम स्कंद नवम अध्याय पारायण श्रृंखला में हार्दिक स्वागत एवं अभिनंदन है। प्रकृति इस अध्याय में युधिष्ठिर जी का भीष्म पितामह जी के पास जाना और भीष्म पितामह जी का भगवान श्री कृष्ण की स्तुति पूर्वक महाप्रस्थान करना, इसका निरूपण इस अध्याय में किया गया है। आइए पारायण श्रृंखला को प्रारंभ करते हैं। अथ नवमोऽध्यायः। श्रुत उवाच इति भीतः प्रजाद्रोहात् सर्वधर्म विवित्सया ततो विनशनं प्रागाद् यत्र देवव्रतोपतत् तदा ते भ्रातरः सर्वे सदस्यैः स्वर्णभूषितैः अन्वगच्छन् रथैर्विप्राः व्यासधौम्यादयस्तथा भगवानपि विप्रर्थे रथेन सदनञ्जयः शतैर्व्यरोचत नृपः कुबेर इव गुह्यकैः दृष्ट्वा निपतितं भूमौ दिवश्च्युतमिवामरम् प्रणेमुः पाण्डवा भीष्मं शानुगाः सहचक्रिणा तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च सप्तम राजर्षयश्च तत्रासन् द्रष्टुं भरतपुङ्गवम् पर्वतो नारदो धौम्यो भगवान् बादरायणः बृहदस्वो भरद्वाजः सशिष्यो रेणुकासुतः वसिष्ठ इन्द्रप्रमदस्त्रितो गृत्समदूषितः कक्षीवान् गौतमोत्रिश्च कौशिकोऽथ सुदर्शनः अन्ये च मुनयो ब्रह्मन् ब्रह्मरातादयो मलाः शिष्यैरुपेताः आजगमुः कश्यपाङ्गिरसादयः तान् श्रमेतान् महाभागान् उपलभ्य वसुत्तमः पूजयामास धर्मज्ञो देशकालविभागवित् कृष्णं च तत्प्रभावज्ञ आसीनं जगदीश्वरं हृदिस्थं पूजयामास माययोपात्तविग्रहं पाण्डुपुत्रानुपासीनान् प्रश्रय प्रेमसङ्गतान् अभ्याचष्टानुरागाश्रयी रन्धीभूतेन चक्षुषा अहो कष्टम् अहोऽन्याय्यं यद्योऽयं धर्मनन्दनाः जीवितुं नार्हत क्लिष्टं विप्रधर्माच्युताश्रयाः संस्थिते तिरथे पाण्डौ पृथा बाल प्रजावधूः युष्मत्कृते बहून् क्लेशान् प्राप्ता तोकवती मुहुः सर्वं कालकृतं मन्ये भवतां च यदप्रियं शपालो यद्वसे लोको वायोरिव घनावलिः यत्र धर्मसुतो राजा गदापाणिर्वृकोदरः कृष्णोस्त्री गाण्डीवम् चापि सुहृत्कृष्णस्ततो विपत् न ह्यस्य करहि चिद्राजन् पुमान् वेद विवित्सितं यद् विजिज्ञासया युक्ता मुह्यन्ति कवयोऽपि तस्मादिदं दैवतन्त्रं व्यवस्य भरतर्षभ तस्यानुविहितो नाथ पाहि प्रजाः प्रभो एष वै भगवान् साक्षात् आद्यो नारायणः पुमान् मोहयन्मायया लोकं गूढश्चरति विष्णुषु अस्यानुभावं भगवान् वेदगुह्यतमं शिवः देवर्षि नारदः साक्षात् भगवान् कपिलो नृप यं मन्यसे मातुलेयं प्रियं मित्रं सुहृत्तमम् अकरो सचिवं दूतं सौहृदादथ सारथिं सर्वात्मनः समदृशो यद्वयस्यानहं कृते तत्कृतं मतिवैषम्यं निरवध्यस्य न कस्यचित् सर्वात्मनः समदृशो यद्वयास्यानहं कृते तत्कृतं मतिवैषम्यं निरवध्यस्य न क्वचित् तथाप्येकान्तभक्तेषु पश्य भूपानुकम्पितं जन्मेषु त्यजतः साक्षात् कृष्णो दर्शनमागतः भक्त्यावेश्य मनो यस्मिन् वाचा यन्नाम कीर्तयन् त्यजन् कलेवरं योगी मुच्यते कामकर्मभिः सदेव देवो भगवान् प्रतीक्षितां कलेवरं यावदिदं हिनोम्यहम् प्रसन्नहासारुणलोचनोल्लसन् मुखाम्बुजो ध्यानपथश्चतुर्भुजः श्रुत उवाच युधिष्ठिरस्तदा कर्णशयानं सरपञ्जरे अपृच्छत् विविधान् धर्मान् ऋषीणां चानुशृण्वतां पुरुषस्वभावविहितान् यथा वर्णं यथाश्रमं वैराग्यरागोपाधिभ्याम् आम्नातो भयलक्षणान् दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागशः स्त्रीधर्मान् भगवद्धर्मान् क्षमाश्रव्याशयो गतः
धर्मार्थ काम मोक्षांश्च सहोपायान्यथा मुने नानाख्यानेतिहासेषु वर्णयामास तत्त्ववित् धर्मं प्रवदस्तस्य सकालः प्रत्युपस्थितः यो योगिनश्छन्दमृत्योर्वाञ्छितस्तुत्तरायणः तदोपसंहृत्य गिरः सहस्रुणि विमुक्तसङ्गः मन आदिपुरुषे कृष्णे लसत्पीतपटे चतुर्भुजे पुरस्थिते मीलितदृग्विधारयत् विशुद्धया धारणया हताशुभस्तदीक्षयैवासु गतायुधव्यथः निवृत्त सर्वेन्द्रियवृत्तिविश्रमस्तुष्टावजन्यं विसृजन् जनार्दनम्। भीष्म उवाच इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभुग्नि ससुखमुपगते क्वचिद् बृहर्तुं प्रकृतिमुपेयुषि यद्भवप्रभाः त्रिभुवनकमलं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरल्लककुला वृताननाब्जं विजय सखेरतिरस्तु मे नवद्या युदितुरगर्जो विधूम्रविश्वकचलुलितश्रमवार्यलङ्कृताशे मम निशिथसरैर्विभिद्यमान त्वचिविलसत्कवचेस्तु कृष्णयात्मा सपदि सखिवचो निशम्य मध्ये निजपरयोर्बलयोर्नथं निवेश्य स्थितवती परसैनिकायुरक्षणा हृतवती पार्थ सखेरतिर्ममास्तु व्यवहितपृतना मुखं निरीक्ष्य स्वजनवधाद्यमुखस्य दोषबुद्ध्या कुमति महरदात्मविद्यया यश्चरणरतिः परमस्य तस्य मेस्तु स्वनिगममपहाय मत्प्रतिज्ञा मृतमधिकर्तुमवप्लुतो रथस्थः धृतरथचरणोऽभ्ययाच्चलद्गुः हरिरिव हन्तुमिभं गतोत्तरीयः क्षितिविशकहतो विशीर्णदंसः क्षतज परिप्लुत आतितायिनो मे प्रसभमभिशशारमद्वधार्थं स भवतु मे भगवान् गतिर्मुकुन्दः विजयरथ कुटुम्ब आत्रतोत्रे धृतहयरस्मिनि तच्छ्रिये क्षणीये भगवति रतिरस्तु मे मुमूर्षोर्यमिह निरीक्ष्य हतागता स्वरूपम् ललितगतिविलासवल्गुहाश प्रणय निरीक्षण कल्पितो रुमानाः कृतमनुकृतवत्य उन्मदान्धा प्रकृति नमन् किल यस्य गोपबध्वः मुनिगण नृपवर्य शङ्कुलेन्ता सदसि युधिष्ठिर राजसूय येषाम् अर्हणमुपपेद ईक्षणीयो मम दृशि गोचर एष आविरात्मा तमिममहमजं शरीरभाजां हृदि हृदिधिष्ठितमात्मकल्पितानां प्रतिदृशमिव नैकधार्कमेकं समधिगतोऽस्मि विधूतभेदमोहः। सूत उवाच कृष्ण एवं भगवती मनोवाग्दृष्टिवृत्तिभिः आत्मन्यात्मानमावेश्य सोऽन्तः श्वास उपारमत सम्पद्यमानमाज्ञाय भीष्मं ब्रह्मणि निष्कले सर्वे बभूवुस्ते तूष्णीं वयांसीव दिनात्यये तत्र दुन्दुभयोनेदुर्देवमानववादिताः संसंसुः साधवो राज्ञां खात्पेतुः पुष्पवृष्टयः तस्य निर्हरणादीनि सम्परे तस्य भार्गव युधिष्ठिरः कारयित्वा मुहूर्तं दुःखितोऽभवत् तुष्टुबुर्मुनयो हृष्टाः कृष्णं तद्गुह्यनामभिः ततस्ते कृष्णहृदयाः स्वाश्रमान् प्रययुः पुनः ततो युधिष्ठिरो गत्वा सह कृष्णो गजाह्वयं पितरं सान्त्वयामास गान्धारीं च तपस्विनीं पित्रा चानुमतो राज्ञा वासुदेवानुमोदितः चकार राज्यं धर्मेण पितृपैतामहं विभुः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे युधिष्ठिरराज्य प्रलम्भो नाम नवमः। हरिः ओम तत्सत। नमो नमः।